मदिरिह गुणसत्ता बन्धकृत्तेष्वसत्ता त्वमृतकृदुपरुन्दे भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादि। मदिः इह गुणसक्ताः बन्धकृत्तेषु असक्ता तु अमृतकृत् उपरुन्दे भक्तियोगः तु सक्तिं महद् अनुगमलभ्या भक्तिः एव अत्र साध्या कपिलतनुः इति त्वं देवहूत्यै न्यगादि। प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यभिहृदविदसाक्षी पुरुष पञ्चविंशा इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादि। प्रकृति महद् अहङ्काराः च मात्राः च भूतानि अपि हृद् अपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागः मुच्यते असौ प्रकृत्या कपिलतनुः इति त्वं देवहूत्यै न्यगादिः। प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयाद् कपिलतनुरिति त्वं देवहूत्यै न्यगादि। प्रकृतिगत गुणौघैः न आज्यते पुरुषः अयं यदि तु सजति तस्यां तद्गुणाः तं भजेरन् मदनु भजत तत्त्व आलोचनैः सह अपि अपेयाद् कपिलतनुः इति त्वं देवहूत्यै न्यगादिः। विमलमधिरुभातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादि। विमलम् अधिह उभातैः आसनाद्यैः मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेत अनुवेलं कपिलतनुः इति त्वं देवहूत्यै न्यगादि। मम गुणगणलीलाकर्णनैकीर्तनाद्यैर्मयि सुरसरिदोघ प्रख्यचित्तानुवृत्ति भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादि। मम गुणगण लीलाकर्णनैः कीर्तनाद्यैः मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सह हि मृत्योः विजेत्री कपिलतनुः इति त्वं देवहूत्यै न्यगादि। अहह बहुलहिंसा सञ्जिदार्तै कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजिदो बाललाळी विशदिः गृहसक्तो
यादनामय्यभक्ता कपिलतनुरिति त्वं देवहूत्यै न्यगादि। अहः बहुलहिंसा सञ्जितार्तेः कुटुम्बं प्रतिदिनम् अनुपुष्णन् स्त्रीजितः बाललाली विशदिः गृहसक्तः यातनां मयि अभक्तः कपिलतनुः इति त्वं देवहूत्यै न्यगादि। युवति जडरघिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोध पीडयोल्लङ्घ्य बाल्यम् पुनरबिबदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादि। युवति जडरघिन्नः जातबोधः अपि अकाण्डे प्रसवगलितबोधः पीडय उल्लङ्घ्य बाल्यं पुनः अबिबद मुह्यति एव तारुण्यकाले कपिलतनुः इति त्वं देवहूत्यै न्यगादि। पितृसुरगणयाजी धार्मिको यो गृहस्था स च निपतति काले दक्षिणादोपगामी मयि निहितमकामं कर्म तूदपदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादि। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिण अधोपगामी मयि निहितम् अकामं कर्म तु उदक्पदार्थं कपिलतनुः इति त्वं देवहूत्यै न्यगादि। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गै विमलमतिरदासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीज्याम्। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिम् अनुगृह्य त्वं गतः योगिसङ्गैः विमलम् अधिः अदसौ भक्तियोगेन मुक्ता त्वम् अपि जनहितार्थं वर्तसे प्रागुदीज्याम्। परमकिमुपहूत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेशा त्वय्युपादल् स्वभक्तिम्। परम किम् उ किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं